कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनश्चिन्वन्नोतिभिस्सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती श्रीरामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा तामेव सिन्धुं दुरिताध्यग्निः तामद्भिवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वां पारयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूश्च पृथिवी बहुला न ऊर्वी भवातोकाय